श्रीमद्भागवते अष्टमस्कन्धे अथ षष्ठोऽध्यायः श्रीशुक उवाच एवं स्तुतः सुरगणैः भगवान् हरिरीश्वरः तेषामाविरभूद्राजन् सहस्रार्कोदयद्युतिः तेनैव महसा सर्वे देवा प्रतिहते क्षणाः नापश्यन् खं दिशच्छोणिम् आत्मानं च कुतो विभुम् विरिञ्चो भगवान् दृष्ट्वा सह शर्वेण तां तनुम् स्वच्छां मरगदश्यामां कञ्च गर्भारुणेक्षणां तप्त हेमावदादेन लसत्कौशेयवाससा प्रसन्नचारु सर्वाङ्गीं सुमुखीं सुन्दरब्रुवं महामणिकिरीटेन केयूराभ्यां च भूषितां कर्णाभरणनिर्भात कपोलश्रीमुखाम्बुजां काञ्चीकलापवलयहारनूपुरशोभितां कौस्तुभाभरणां लक्ष्मीं बिभ्रतीं वनमालिनीं सुदर्शनादिभिस्वास्त्रैः मूर्तिमद्भिरुपासितां तुष्टावदेव प्रवरः सशर्वपुरुषं परं सर्वामरगणैः साकं सर्वाङ्गैरवनिं गतैः ब्रह्मोवाच अजात जन्मस्थिति संयमाया गुणाय निर्वाण सुखार्णवाय अणोरणिं ने परिगण्य धाम्ने महानुभावाय नमो नमस्ते रूपं तवैतत्पुरुषर्षभेद्यं श्रेयोर्तिभिर्वैदिकतान्त्रिकेण योगेन धातः सहनस्त्रिलोकान् पश्याम्यमुष्मिन्नुह विश्वमूर्तौ त्वय्यग्र आसीत् त्वयि मध्य आसीत् त्वय्यन्त आसीदिदमात्मतन्त्रे त्वमादिरन्तो जगतोऽस्य मध्यं घटस्य मृत्स्नेव परः परस्मात् त्वं माययात्माश्रयया स्वयेदं निर्माय विश्वं तदनुप्रविष्टः पश्यन्ति युक्ता मनसा मनीषिणो गुणव्यवायेऽप्यगुणं विपश्चितग यथाग्निमेदस्य मृतं च गोषु भुव्यन्नमं बूद्यमने च वृत्तिं योगैर्मनुष्या अधियन्ति हि त्वां गुणेषु बुद्ध्या कवयो वदन्ति तं त्वां वयं नाथ समुज्जिहानं सरोजना भाति चिरेप्सितार्थं दृष्ट्वा गदा निर्वृतिमद्य सर्वे गजादवार्ता इव गाङ्गमम्बग सत्त्वं विदत्स्वाखिल लोकपालाः वयं यदर्थास्तव पादमूलं समागतास्ते बहिरन्तरात्मन् किं वान्य विज्ञाप्यमशेष साक्षिणः अहं गिरित्रश्च सुरादयो ये दक्षादयोग्नेरिव केतवस्ते किं वा विदामेश पृथग् विभाताः विधत्स्व शम्नो द्विजदेव मन्त्रम् श्रीशुक उवाच एवं विरिञ्चादिभिरीडितस्तद् विज्ञाय देशां हृदयं तथैव जगादजीमूतगभीरया गिरा बद्धाञ्जलीन् संवृत सर्वकारकान् एक एवेश्वरस्तस्मिन् सुरकार्ये सुरेश्वरः विहर्तु कामस्तानाथ समुद्रोन्मथनादिभिः श्रीभगवानुवाच हन्त ब्रह्मन्नहो शम्भो हे देवा मम भाषितम् शृणुतावहिता सर्वे श्रेयो वस्याद्यथा सुराः या तदानवदैतेयैः तावत्सन्धिर्विधीयताम् कालेनानुगृहीतैस्तैः यावद्वो भव आत्मनः अरयोभिः सन्धेयाः सति कार्यार्थगौरवे अहिमूषकवद्देवाः ह्यर्थस्य पदवीं गतैः अमृतोत्पादने यत्नः क्रियतामविलम्बितम्
यस्य पीतस्य वै जन्तुः मृत्युग्रस्तो मरो भवेत् क्षिप्ता क्षीरो दधौ सर्वाः वीरुतृणलतौषधीः मन्थानं मन्दरं कृत्वा नेत्रं कृत्वा तु वासुकिं सहायेन मया देवाः निर्मन्तध्वमतन्द्रिताः क्लेशभाजो भविष्यन्ति दैत्या यूयं फलग्रहाः यूयं तदनुमोदध्वं यदिच्छन्त्यसुरासुराः न संरम्भेण सिध्यन्ति सर्वेऽर्था सान्त्वया यथा न भेतव्यं कालकूटाद् विषाज्जलदि सम्भवात् लोभकार्यो नवो जातु रोषकामस्तु वस्तुषु श्रीशुक उवाच इति देवान् समादिश्य भगवान् पुरुषोत्तमः तेषामन्तर्धदे राजन् स्वच्छन्दगतिरीश्वरः अथ तस्मै भगवते नमस्कृत्य पितामहः भवश्च जग्मतु स्वं स्वं धामोपेयुर्बलिं सुराः दृष्ट्वा रीनप्यसंयत्तान् जातक्षोभान् स्वनायकान् न्यषेदद्धैत्यराट् श्लोक्यः सन्धि विग्रहकालवित् ते वैरोजनिमासीनम् गुप्तं चासुरयूथपैः श्रिया परमया जुष्टं जिताशेषमुपागमन् महेन्द्रश्लक्ष्णया वाचा सान्त्वयित्वा महामतिः अभ्यभाषत तत्सर्वं शिक्षितं पुरुषोत्तमात् तदरोचत दैत्यस्य तत्रान्ये ये सुराधिपाः शम्बरोरिष्टनेमिश्च ये च त्रिपुरवासिनः ततो देवासुरा कृत्वा संविदं कृतसौहृदाः उद्यमं परमं चक्रुः अमृतार्थे परन्तप ततस्ते मन्दरगिरिम् ओजसोत्पाट्य दुर्मदाः नदन्त उददिं निन्युः शक्ता परिगभाहवः दूरभारोद्वः श्रान्ताः शक्रवैरोचनादयः अपारयन्तस्तं वोढुं विवशा विजहुपथि निपतंसगिरिस्तत्र बहूनमरदानवान् चूर्णयामास महता भारेण कनकाचलः तांस्तदा भग्नमनसो भग्नबाहूरुकन्धरान् विज्ञाय भगवांस्तत्र बभूव गरुडध्वजः गिरिपातविनिष्पिष्टान् विलोक्यामरदानवान् ईक्षया जीवयामास निर्जरान् निर्व्रणान् यथा गिरिं चारोप्य गरुडे हस्तेनैकेन लीलया आरुह्य प्रययौ अब्धिं सुरासुरगणैर्हृदग अवरोप्य गिरिं स्कन्दात् सुपर्णपतताम्बरः ययौ जलान्त उत्सृज्य हरिणा स विसर्जितग इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्दे अमृतमदने मन्दराचलानयनं नाम षष्ठोऽध्यायः।